ఓం నాగరాజాయ నమ శ్రీ నవనాగదేవతా స్తోత్రం ఈ స్తోత్రాన్ని భక్తితో పారాయణం చేయటం వలన సంతాన ప్రాప్తి సంతాన రక్షణ బాధల నుండి విముక్తి అన్నింటా విజయం కలుగుతుంది ఈ స్తోత్రాన్ని నాగదేవతా దర్శన కాలంలో లేదా పూజా సమయంలో పఠించటం వలన విషభయం తొలుగుతుందని ఫలశ్రుతి అనంతం వాసుకిం శేషం पद्मनाभं च कम्बलं शङ्खपालं धृतराष्ट्रं तक्षकं कालियम् तथा एतानि नवनामानि नागानां च महात्मनां नित्यं, पठेन्नित्यम् प्रातःकाले विशेषतः संतानं प्राप्यते नूनं सन्तानस्य च रक्षकाः सर्वबाधाः विनिर्मुक्तः सर्वत्र विजयी भवेत् सर्पदर्शनकाले वा पूजाकाले च यः पठेत् तस्य विषभयं नास्ति सर्वत्र विजयी भवेत् ॐ नागराजाय नमः प्रार्थयामि नमस्करोमि अनन्तं वासु शेषं पद्मनाभं च कम्बलं शङ्खपालं धृतराष्ट्रम् तक्षकं कालियं तथा एतानि नवनामानि नागानां च महात्मनां सायंकाले पठेन् नित्यं प्रातःकाले विशेषतः सन्तानं प्राप्यते नूनं सन्तानस्य च रक्षकाः सर्वबाधाः विनिर्मुक्तः सर्वत्र भवेत् सर्पदर्शनकाले वा पूजाकाले च यः पठेत् तस्य विषभयं नास्ति सर्वत्र भवेत् ॐ नागराजाय नमः प्रार्थयामि नमस्करोमि अनन्तं वासु शेषं पद्मनाभं च कम्बलं शङ्खपालं धृतराष्ट्रं तक्षकं कालियं तथा एतानि नवनामानि नागानां च महात्मनां सायंकाले नित्यं प्रातःकाले विशेषतः सन्तानं प्राप्यते नूनं सन्तानस्य च रक्षकाः सर्वबाधाः विनिर्मुक्तः सर्वत्र भवेत् सर्पदर्शनकाले वा पूजाकाले च यः पठेत् तस्य विषभयं नास्ति सर्वत्र भवेत् ॐ नागराजाय नमः प्रार्थयामि नमस्करोमि अनन्तं वासु शेषं पद्मनाभं च कम्बलं शङ्खपालं धृतराष्ट्रं तक्षकं कालियं तथा एतानि नवनामानि नागानां च महात्मनां सायंकाले पठेन् नित्यं प्रातःकाले विशेषतः सन्तानं प्राप्यते नूनं सन्तानस्य च रक्षकाः सर्वबाधाः विनिर्मुक्तः सर्वत्र विजयी भवेत् सर्पदर्शनकाले वा पूजाकाले च यः पठेत् तस्य विषभयं नास्ति सर्वत्र भवेत् ॐ नागराजाय नमः प्रार्थयामि नमस्करोमि अनन्तं वासु शेषं पद्मनाभं च कम्बलं शङ्खपालं धृतराष्ट्रं तक्षकं कालियं तथा एतानि नवनामानि नागानां च महात्मनां सायंकाले नित्यं प्रातःकाले विशेषतः सन्तानं प्राप्यते नूनं सन्तानस्य च रक्षकाः सर्वबाधाः विनिर्मुक्तः सर्वत्र विजयी भवेत् सर्पदर्शनकाले वा पूजाकाले च यः पठेत् तस्य विषभयं नास्ति सर्वत्र विजयी भवेत् ॐ नागराजाय नमः प्रार्थयामि नमस्करोमि अनन्तं वासु शेषं पद्मनाभं च कम्बलं शङ्खपालं धृतराष्ट्रं तक्षकं कालियं तथा एतानि नवनामानि नागानां च महात्मनां सायंकाले नित्यं प्रातःकाले विशेषतः सन्तानं प्राप्यते नूनं सन्तानस्य च रक्षकाः सर्वबाधाः विनिर्मुक्तः सर्वत्र विजयी भवेत् सर्पदर्शनकाले वा पूजाकाले च यः पठेत् तस्य विषभयं नास्ति सर्वत्र भवेत् ॐ नागराजाय नमः प्रार्थयामि नमस्करोमि अनन्तं वासु शेषं पद्मनाभं च कम्बलं शङ्खपालं धृतराष्ट्रं तक्षकं कालियं तथा एतानि नवनामानि नागानां च महात्मनां सायंकाले नित्यं प्रातःकाले विशेषतः सन्तानं प्राप्यते नूनं सन्तानस्य च रक्षकाः सर्वबाधाः विनिर्मुक्तः सर्वत्र विजयी भवेत् सर्पदर्शनकाले वा पूजाकाले च यः पठेत् तस्य विषभयं नास्ति सर्वत्र भवेत् ॐ नागराजाय नमः प्रार्थयामि नमस्करोमि अनन्तं वासु शेषं पद्मनाभं च कम्बलं शङ्खपालं धृतराष्ट्रं तक्षकं कालियं तथा एतानि नवनामानि नागानां च महात्मनां सायंकाले नित्यं प्रातःकाले विशेषतः सन्तानं प्राप्यते नूनं सन्तानस्य च रक्षकाः सर्वबाधाः विनिर्मुक्तः सर्वत्र विजयी भवेत् सर्पदर्शनकाले वा पूजाकाले च यः पठेत् तस्य विषभयं नास्ति सर्वत्र भवेत् ॐ नागराजाय नमः प्रार्थयामि नमस्करोमि अनन्तं वासु शेषं पद्मनाभं च कम्बलं शङ्खपालं धृतराष्ट्रं तक्षकं कालियं तथा एतानि नवनामानि नागानां च महात्मनां सायंकाले पठेन् नित्यं प्रातःकाले विशेषतः सन्तानं प्राप्यते नूनं सन्तानस्य च रक्षकाः सर्वबाधाः विनिर्मुक्तः सर्वत्र भवेत् सर्पदर्शनकाले वा पूजाकाले च यः पठेत् तस्य विषभयं नास्ति सर्वत्र भवेत् ॐ नागराजाय नमः प्रार्थयामि नमस्करोमि अनन्तं वासु शेषं पद्मनाभं च कम्बलं शङ्खपालं धृतराष्ट्रं तक्षकं कालियं तथा एतानि नवनामानि नागानां च महात्मनां सायं काले पठे नित्यं काले विशेषतः सन्तानं प्राप्यते नूनं सन्तानस्य च रक्षकाः सर्वबाधाः विनिर्मुक्तः सर्वत्र भवेत् सर्पदर्शनकाले वा पूजाकाले च यः पठेत् तस्य विषभयं नास्ति सर्वत्र भवेत् ॐ नागराजाय नमः प्रार्थयामि नमस्करोमि अनन्तं वासुकिं शेषं पद्मनाभं च कम्बलं शङ्खपालं धृतराष्ट्रं तक्षकं कालियं तथा एतानि नवनामानि नागानां च महात्मनाम् सायं काले नित्यं प्रातः काले विशेषतः सन्तानं प्राप्यते नूनं सन्तानस्य च रक्षकाः सर्वबाधाः विनिर्मुक्तः सर्वत्र भवेत् सर्पदर्शनकाले वा पूजाकाले च यः पठेत् तस्य विषभयं नास्ति सर्वत्र भवेत् ॐ नागराजाय नमः प्रार्थयामि नमस्करोमि इति श्रीनवनागस्तोत्रं सम्पूर्णम्